భగవత్యై భార్గవ్యై నమో నమః. శుభోదయం. చక్కని శ్రీ క్రోధినామ సంవత్సరం, ఉత్తరాయణం, వసంత ఋతువు, చైత్రమాసం, కృష్ణపక్షంతో కూడినటువంటి చక్కని సప్తమి తిథిపూర్వకంగా సాగుతున్నటువంటి జయవారం అనబడేటువంటి మంగళవారం. అదిగో మాతృమూర్తి, మంత్రమూర్తి అయినటువంటి దేవతామూర్తి సాక్షాత్ శ్రీమతి పద్మావతీదేవి అంగరంగ వైభోగంగా తమ యొక్క నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని నిర్వహించుకునేటువంటి శుభక్షణాలు. అమ్మా, అద్భుతమైనటువంటి రీతితో ఆనందాన్ని కలిగించేటువంటి శక్తి రూపం పరమాత్మ యొక్క స్వరూపమైనటువంటి దివ్యమూర్తి ప్రణత సురేశ్వరి భారతి భార్గవి శోక వినాశిని రత్నమయే మణిమయ భూషిత కర్ణ విభూషణ శాంతి సమావృత హాస్యముఖే నవనిధిదాయిని కలిమలహారిణి కవిత ఫలప్రద పవిత్రం శతోద్యమగం హిరణ్మయం తేన బ్రహ్మవిదో వయం పూతం బ్రహ్మ పుణీమహే ఇంద్రస్సు నీతి సహమా పునాతో సోమస్వస్త్యా వరుణః సమీక్ష్య యమో రాజా ప్రమృణాభిః పునాతు మా జాతవేదామోర్జయంత్యా పునాతో భూర్భువః స్వః తచ్చయ్యోరావృణీమహే గాతుర్యజ్ఞాయ గాతుర్యజ్ఞపతయే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వం జిగాతు భేషజం షన్నో అస్తు ద్విపదే షంచతుష్పదే. ఓం శాంతి శాంతి శాంతి. వరుణశ్రుతే హవామద్యా చ మృళయా త్వామావస్వరాజాగ తత్వాయామి బ్రహ్మణా వందమానస్తదాశాస్తే యజమానో హవిర్భిః అహలమానో వరుణేహ బోద్ధురో సజ్జ సబాలాయుః ప్రమోషేః తన్నో అగ్నివరుణస్య విద్వాన్ దేవస్య హలో అవాయాసి శ్రేష్ఠాః జ్యేష్ఠో వహ్నేతమశ్వాసో జానో విశ్వా దేశాగ్న్యస్య ప్రమోమోధ్యస్మత్ సత్పన్నో అగ్నివమో భావో తేనేదిష్ఠో అస్యా ఉషసో వ్యుష్టో అవాయక్ష్వనో వరుణగ్రరాణో వేగప్రలేఖజ్ఞ స్వహవో నయధ్యే మహేమోషో మాతరజ్ఞ సువ్రతానామృతస్య పత్ని పవసే హువేమా త్వే క్షత్రామజరంతే మురోచేజ్ఞ సుశర్మా నమదే దిగ్ఞ సుప్రణేతిం సుత్రామాణం పృథివేంద్యామనేహ సజ్ఞ సుశర్మాణమదే దిగ్ఞ సుప్రణేతిం దైవేన్నావజ్ఞ స్వరిత్రామనాగ సమస్రావంతే మారోహేమా స్వస్తయే సునావమారోహ్య యమశ్రావంతే మనాగసం శతారిత్రాజ్ఞ స్వస్తయే ఆనో మిత్రావరుణాఘృతైర్గౌయోధిముక్షతం మధ్వారజాగ్రసే సుక్రతో ప్రభాహవాసి శ్రుతం జీవసేన ఆనో
गव्योतिमक्षतं घृतेन आमाजने श्रवयत युवाना श्रुतं मे मित्र वरुणाः वेमा शन्नो भवन्तो वाजिनो हवेषु देवतादा मितद्रावस्वर्गाः जम्भयन्तो हिमृगज्ञ रक्षाज्ञ सिसनेम्यस्मद्यो यवह्नमेवाः तेनो अर्वन्तो हवनश्रुतो हवं विश्वे शृण्वन्तो वाजिनो मितद्रावः सहस्रसा मेधसा ता इवत्मना महोय धनज्ञ समेधेषो जभ्रे वाजे वाजवत वाजिनो नो धनेषु विप्रा अमृतार्जज्ञा अस्य मध्वप्यबतमादय ध्वं तृप्तायाधपथिभिर्देवयानेः आमावाजस्य प्रसवो जगम्यादे मेद्या वा पृथिवे विश्वरोपे आमागन्तं पितरा मातरा युवमामा सोमो अमृतत्वाय गम्यात् वाजेन वाजितो वाजज्ञ सरिष्यन्तः सहस्रसा मेधसा दायवत्मना महोय धनज्ञ समिथेषो जभ्रे वाजे वाजे मत वाजिनो नो धनेषु विप्रा अमृतार्तज्ञाः अस्य मध्वप्यभतमादयध्वं तृप्तायाधपथिभिर्देवयानेः समेद्धो अग्न्यः समेधासु समेद्धो वरेण्यः गायत्रे छन्द इन्द्रियन्द्रवर्गोर्वयो दधुः तनो न पाच्छुचो रतस्तनोपाश्च सरस्वते उष्ण्यः छन्द इन्द्रियन्दित्यवाड्गोर्वयो दधुः इलाभिरग्निरेड्यः सोमो देवो अमर्त्यः अनुष्टुप् बृहते छन्द अनुष्टुप् छन्द इन्द्रियं पञ्चाविर्गोर्वयो दधुः सोबर्हिरग्निः पोषण्वांस्तेर्नबर्हिरमर्त्यः बृहते छन्द इन्द्रियन्द्रे वत्सो गौर्वयो दधुः दुरो देवेर्दिशो महेर्ब्रह्मा देवो बृहस्पते पङ्क्तिश्छन्द इहेन्द्रियन्दर्यवाड् गौर्वयो दधुः उषे यक्ष्वे सुपे सा विश्वे देवा अमर्त्याः त्रष्टुप्छन्द इहेन्द्रियं पष्ठवाड् गौर्वयो दधुः देव्याहोताराभिषजेन्द्रेण सयुजा युजा जगते छन्द इन्द्रियमानड्वान् गौर्वयो दधो तिस्रैला सरस्वते भारते मरुतो विशाः विराट्छन्द इहेन्द्रियं धनुर्गोर्नवयो दधुः त्वष्टा तुरेप अद्भुत इन्द्राग्ने पुष्टिवर्धनां विपदाच्छन्द इन्द्रियमुक्षा गौर्नवयो दधुः शमिता नो वनस्पतिः सविता प्रासुवन्भगम् ककुप्छन्द इहेन्द्रियं वशावेहद्वयो दधुः स्वाहा यज्ञं वरुणः स्वक्षत्रो भेषज कारत् अतिच्छन्द इन्द्रियं बृहद्ऋषभो गौर्वयो दधुः वसन्तेन ऋतुना देवा वसवस्त्रवृताः स्तुताः रथन्तरेण तेजसा हविरिन्द्रेवयो दधुः ग्रीष्मेण ऋतुना देवा रुद्राः पञ्चदश स्तुताः बृहता यशसा बलज्ञ हविरिन्द्रे
पयो दधुः वर्षाभर्ऋतुनादित्यास्तोमे सप्तदशे स्तुताः वैरूपेण विशौजासा हविरिन्द्रे पयो दधुः शारदेन ऋतुना देवा एकविघ्नेश प्रभवस्तुताः वैराजेन श्रिया श्रियज्ञ हविरिन्द्रे पयो दधुः हेमन्तेन ऋतुना देवास्त्रेणवे मरुतस्तुताः बलेन शक्वारे सह हविरिन्द्रे पयो दधुः शैशवेन ऋतुना देवास्त्रायस्तृग्शमृताः स्तुताः सत्येन रेवते अक्षत्रज्ञ हविरिन्द्रे पयो दधुः होदा यक्षत्समिधाग्निमिलस्पादेष्विनेन्द्रज्ञ सरस्वते मजोधूम्रोणगोधो मे कुबालैर्भेषजं मधो सष्पैर्न तेजा इन्द्रियं वयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षत्तनो न पात् सरस्वते मविर्मेषो न भेषजं पथा मधुमता भरन्नश्विनेन्द्राय वीर्यम् वदारैरुपवाकाभिर्भेषजन्तोक्माभिः पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षन्नराशज्ञ सन्ननग्नहुम्पतिज्ञ सुराया भेषजं मेषः सरस्वते वृषग्रथो न चन्द्र्यश्विनोर्पपा इन्द्रस्य वीर्यम् वदारैरुपवाकाभिर्भेषजन्तोक्माभिः पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षदिलेलित आजुह्वानः सरस्वतीमिन्द्रं बलेन वर्धयन् वृषभेन लवेन्द्रियमश्विनेन्द्राय भेषजम् यवेः कर्कन्धोभिर्मधो लाजिर्नमासरं पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षत्बर्हिरोर्णं मृदा भिषङ्ना सत्या भिषजाश्विनाश्वा शिशोमते भिषग्धेन सरस्वते भिषगे दुह इन्द्राय भेषजं वयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षद्दुरोदिशक्कवश्यो न व्यचस्वति रश्वेभ्यान्न दुरोदिश इन्द्रो न रोदसे दुघे दुहेदेनो सरस्वत्यश्विनेन्द्राय भेषजम् शुक्रन्न ज्योतिरिन्द्रियं वयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षत्स्वपेशा सोषेण क्तं दिवाश्विना समञ्जाते सरस्वत्या त्विषमिन्द्रेण भेषजम् शेनो नरजसा हृदा श्रिया नमासारं वयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षद्देव्या होदाराभिषजाश्विनेन्द्रन्न जाग्रे विधिवानक्तन्न भेषजेः सोषज्ञ सरस्वते भिषक्सेसे न दुह इन्द्रियं पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाद्यस्य होदर्यजाम् होदा यक्षत्तिस्रो देवैर्न भेषजन्द्रयस्त्रधात पोपसो रूपमिन्द्रे हिरण्ययमश्विनेलान भारते वाचा सरस्वते मह इन्द्राय दुह इन्द्रियं वयस्वामः परिश्रुता
घृतं मधुव्यन्वाजस्य होदर्यजा होदायक्षत्सुरेत सन्त होदायक्षत्सुरेत समृषभन्नर्यापसंवष्टा रमिन्द्र मश्विनाभिषजन्न सरस्वते मोजो न ज्योतिरिन्द्रियं मृको नरभसोऽभिषग् यशस्वरायाभिषजग्श्रिया नमासरम्भय सोमः परिश्रुता घृतं मधुव्यन्वाजस्य होदर्यजा होदायक्षद्वनस्पतिर्गशमितारगशतक्रत्वं भीमन्न मन्योग्राजानं व्याघ्रन्नमसाश्विना भामज्ञ सरस्वते भिषगिन्द्राय द्वयेन्द्रियं पयस्वमः परिश्रुता घृतं मधुव्यन्वाजस्य होदर्यजा होदायक्षदग्निज्ञस्वाहाज्यस्य स्तोकानाज्ञस्वाहा मेधसां पृथक् स्वाहाच्छागमश्वेभ्याज्ञस्वाहा मेषज्ञ सरस्वत्यै स्वाहा ऋषभमिन्द्राय सिंहाय सहस इन्द्रियज्ञस्वाहाग्निर्नभेषजज्ञस्वाहा सोममिन्द्रियम् स्वाहेन्द्रज्ञसूत्रामानज्ञसवितारं वरुणं भिषजां पतिज्ञस्वाहा वनस्पतिं प्रियं पाथो न भेषजम् स्वाहा देवा आज्यपाजोषाणो अग्निर्भेषजं वयस्वमः परिश्रुता घृतं मधुव्यन्वाजस्य होदर्यजा होदायक्षदश्विनौ छागस्य वपाय मेधसो जुषेदाग्निहविर्होदर्यजा होदायक्षत्सरस्वते मेषस्य वपाय मेधसो जुषताग्निहविर्होदर्यजा होदायक्षदिन्द्रमृषभस्य वपाय मेधसो जुषताग्निहविर्होदर्यजा होदायक्षदश्विनौ सरस्वतेमिन्द्रज्ञ सूत्रामानमिमे सोमाः सुरामाः नश्चागैर्नमेषैर्षभे सुतोः षष्पैर्नतोक्माभर्लाजैर्महस्वन्दो मधामासरेण परिष्कृताः शुक्राः पयस्वन्तोऽमृताः प्रस्थे दावो मधुश्च्युतस्तानश्विना सरस्वतेन्द्रसूत्रामावृत्रः जुषन्ताग्सौम्यं मधु पिबन्तो मदन्तो व्यन्तो होदर्यजा होदायक्षदश्विनौ छागस्य हविषा मध्यमध्यतो मेधवद्भृतं पुराद्वेषोभ्यः पुरा पौरुषेया गृभः घत्तान्नूनं घासे अज्रानायवस प्रथमानाग् स्वमत्क्षारणाग्शतरुद्रिव्यानामग्नि श्वात्तानां पेवोपलसनानाम् पार्श्वतश्रोणितश्रेदामत उत्सादतोऽङ्गादङ्गा तवत्तानाङ्गरत एवाश्विना जुषेदाग्निहविर्होदर्यजा होदायक्षत्सरस्वते मेषस्य हविष आवाय दद्यमध्यतो मेद उद्धृतं पुराद्वेषोभ्य पुरा पौरुषेया गृभः घसन्नोनं घासे अज्रानायवस प्रथमानाग् स्वमत्क्षरणाग्शतरुद्रियो नामग्निष्वात्तानां
पिबो भवसनानाम् आर्श्वतश्रोणिदर्शितामत उत्सादतोऽङ्गादङ्गा अवत्तानाङ्करा देवज्ञा सरस्वते युषताग्राहविर्होदर्यजान् होदा यक्षदिन्द्रामृषभस्य हविष आवाय दद्यमध्यतो मेद उद्धृतं पुराद्वेषोऽभ्यः पुरा पौरोषेयागृभा घसन्नोऽनङ्घासे अज्रनायवस प्रथमानाग् स्वमत्क्षरणाग् शतरुद्रियो नामग्नि स्वात्तानां देवो भवसनानाम् पार्श्वतश्रोणिदर्शितामत उत्सादतोऽङ्गादङ्गा नवत्तानाङ्कर देवमिन्द्रो युषता अग्निहविर्होदर्यजा होदा यक्षद्वनस्पतिमभिः पिष्टतमया प्रभिष्ठया रशनया धीता यत्राश्विनोच्छागस्य हविषः प्रिया धामानि यत्र सरस्वत्यामेषस्य हविषः प्रिया धामानि यत्रेन्द्रस्य ऋषभस्य हविषः प्रिया धामानि यत्राग्नेः प्रिया धामानि यत्र सोमस्य प्रिया धामानि यत्रेन्द्रस्य सुत्राम्नः प्रिया धामानि यत्र सवितुः प्रिया धामानि यत्र वरुणस्य प्रिया धामानि यत्र वनस्पतेः प्रिया पाथाग्नसे यत्र देवानामाज्यपानां प्रिया धामानि यत्राग्नेर्होतः प्रिया धामानि तत्रैतान् प्रस्तुत्येवोपस्तुत्येवोपावस्रक्षद्रभीयस इव कृत्वेकरदेवं देवो वनस्पतिर्युषता अग्निहविर्होदर्यजा होदा यक्षदग्न्यज्ञस्पष्टकृतमयो लग्निरश्विनोश्चागस्य हविषप्रिया धामान्ययात् सरस्वत्या मेषस्य हविषप्रिया धामान्ययालिन्द्रस्य ऋषभस्य हविषः प्रिया धामानि अयालग्नः प्रिया धामान्ययात् सोमस्य प्रिया धामान्ययालिन्द्रस्य सुत्राम्नः प्रिया धामानि अयाट्सवितुः प्रिया धामान्ययात् वरुणस्य प्रिया धामान्ययात् वनस्पतेः प्रिया पाथाग्नसे देवानामाज्यपानां प्रिया धामानि यक्षदग्नार्होतः प्रिया धामानि यक्षत्वं महिमानमाय जतामेज्य इष कृणोतु सो अध्वरा जातवेद युषता अग्निहविर्होदर्यजा देवं बर्हिः सरस्वते सुदेवमिन्द्र अश्विना तेजो न चक्षो रक्षोर्बर्हिषा दधुरिन्द्रियं वासुपने वसुधेयस्य व्यन्तयजा देवेर्द्वारो अश्विना भिषजेन्द्र सरस्वती पुराणन्न वीर्यन्न सिद्वारो दधुरिन्द्रियं वासुपने वसुधेयस्य व्यन्तयजा देवे उषासा अश्विना सुत्रामेन्द्रे सरस्वते बलन्न वाचमास्य उषाभ्यां दधुरिन्द्रियं वासुपने वसुधेयस्य व्यन्तयजा देवे ज्योष्ठे सरस्वत्यश्विनेन्द्रमवर्धयन् श्रोत्रर्णकर्णयोर्यशो ज्योष्ठेभ्यः दधुरिन्द्रियं वासुपने वसुधेयस्य व्यन्तयजा
देवे ऊर्जाहो दे दुघे सुदुघेन्द्र सरस्वत्यश्विना भिषजावतः शुक्रन्न ज्योतिस्तनयो राहुत् दत्त इन्द्रियं वसुवने वसुधेयस्य व्यन्त्वयजा देवानां भिषजाहोतार इन्द्रमश्विना पषट्कारे सरस्वते त्रिषिन्न हृदय मतिम् होतृभ्यां दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्द्वयजा देवेस्तिस्रस्तिस्रो देवेरश्विनेला सरस्वती शोषन्न मध्येनाभ्यामिन्द्राय दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्द्वयजा देव इन्द्रो नरोषज्ञसत्रिवरोधः सरस्वत्या शिभ्यामीयते रथः प्रेतो नरोपममृतं जनेत्रमिन्द्राय त्वष्टा दधदिन्द्रियोणे वसुवने वसुधेयस्य व्यन्तयजा देवो देवैर्वनस्पतिर्हिरण्यपर्णो अश्वेभ्यः सरस्वत्या स्वपिप्पल इन्द्राय पच्यते मधु ओजो न ज्योतिर्षभो न भामं वनस्पतिर्नो दधदिन्द्रियाणि वसुवने वसुधेयस्य व्यन्तयजा देवं बर्हिर्वारे तेनामध्वरेस्तेर्नमश्वेभ्यः मूर्णं मृदा सरस्वत्या स्योनमिन्द्रते सदाः ईशाये मन्योज्ञराजानं बर्हिषा दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्तयजा देवो अग्निस्वेटकृद्देवान्यक्षद्यथा यथज्ञ होतारा इन्द्रमश्विना वाचा वाचज्ञ सरस्वते मग्निज्ञ सोमज्ञ स्वेटकृत् स्वेट्ट इन्द्रसूत्रामासविता वरुणोऽभिषगिष्टो देवो वनस्पति स्वेट्टा देवा अज्यपोः स्वेट्टो अग्निरग्निना होताहोत्रे स्वेट्टकृद्यशो न दधदिन्द्रियमोर्जमपचितिज्ञ स्वधां वसुवने वसुधेयस्य व्यन्तयजा अग्निमद्यहोतारमवृणेतायै यजमानः पचन् भक्तेः पचन् पुरोलाशं बध्नन्निन्द्राय त्रयोदशेच्छागम् अग्निमद्यहोतारमवृणेतायै यजमानः पचन् भक्ते पचन् पुरोलाशान् बध्नन्नश्वेभ्यः छागज्ञ सरस्वत्यै मेषमिन्द्राय ऋषभम् सुन्वन्नश्वेभ्यः सरस्वत्या इन्द्राय सुत्राम्ने सुरासोमान् सोपस्था अद्य देवो वनस्पतेरभवदश्वेभ्यः छागेन सरस्वत्यै मेषेणेन्द्राय ऋषभेण अक्षज्ञस्तान्मेदस्तः प्रदेवजता गृभे शतावे वर्धन्त पुरोलाशैरपोरश्विना सरस्वतेन्द्रसूत्रामासुरासोमान् त्वामद्यर्षेणान्नपादवृणे तायै यजमानो बहुभ्यः असङ्गतेभ्यः येष मे देवेषु वसुवार्यो यक्षदयिते ताया देवादेवदानान्यदुस्तान्यस्मा आच गुरस्वेषितश्च होतरसे भद्रवाच्या प्रेषितो मानुषस्वोक्तभाकाय सूक्ता ब्रूहि। ओम अयज्ञः वै एषः यः असामा अग्ने एति याहि वीतये इति आह
रथन्तरस्येति रथं तरस्य एषः वर्णः तं त्वा समिद्भिरिति समिद्भिः अङ्गिरः इति आह वामदेव्यस्येति वामदेव्यस्य एषः वर्णः बृहत् अग्ने सुवीर्यमिति सुवीर्यम् इति आह बृहतः एषः वर्णः यत् एतं तृचम् अन्वाहेत्यनु आह यज्ञम् एव तत् सामन्वन्तमिति सामन्वन्तं करोति अग्निः अमुष्मिन् लोके आसीत् आदित्यः अस्मिन् तौ इमौ लोकौ अशान्तौ आस्तां ते देवाः अब्रुवन् एति इता इमौ विपरीति ऊहामा इति अग्ने एति याहि वीतये इति अस्मिन् लोके अग्निम् अदधुः बृहत् अग्ने सुवीर्यमिति सुवीर्यम् इति अमुष्मिन् लोके आदित्यं ततः वै इमौ लोकौ अशाम्यताम् यत् एवम् अन्वाहेत्यनु आह अनयोः लोकयोः शान्त्यै शाम्यतः अस्मै इमौ लोकौ यः एवं वेद पञ्चदशेति पञ्चदशासामिधेनीरिति सामिधेनीः अन्विति आह पञ्चदशेति पञ्चदश वै अर्धमासस्येत्यर्धमासस्य रात्रयः अर्धमासश इत्यर्धमासाशः संवत्सर इति संवत्सरः आप्यते तासां त्रीणि च शतानि षष्टिः च अक्षराणि तावतीः संवत्सरस्येति संवत्सरस्य रात्रयः अक्षरश इत्यक्षराशः एव संवत्सरमिति संवत्सरम् आप्नोति नृमेध इति नृमेधः च परुच्छेपः च ब्रह्मवाद्यमिति ब्रह्मवाद्यम् अवदेताम् अस्मिन् दारौ आर्द्रे अग्निं जनयाव यतः नौ ब्रह्मीयान् इति नृमेध इति नृमेधः अभीति अवदत् सः धूमम् अजनयत् परुच्छेपः अभीति अवदत् सः अग्निम् अजनयत् ऋषे इति अब्रवीत् यत् समावत् विद्वा कथा त्वम् अग्निम् अजीजनः न अहम् इति सामिधेनीनामिति सामिधेनीनाम् एव अहं वर्णं वेद इति अब्रवीत् यत् घृतवदिति घृतावत् पदम् अनूच्यत इत्यनु उच्यते सः आसां वर्णः तं त्वा समिद्भिरिति समिद्भिः अङ्गिरः इति आह सामिधेनीष्विति सामिधेनीषु एव तत् ज्योतिः जनयति स्त्रियः तेन यत् ऋचः स्त्रियः तेन यत् गायत्र्यः स्त्रियः तेन यत् सामिधेन्य इति सामिधेन्यः वृषन्वतीमिति वृषन्वतीम् अन्विति आह तेन पुग्गुस्वतीः तेन सेन्द्र इति सा इन्द्राः तेन मिथुनाः अग्निः देवानां दूतः आसीत् उशना काव्यः असुराणाम् तौ प्रजापतिमिति प्रजापतिं प्रश्नम् ऐतां सः प्रजापतिरिति प्रजापतिः अग्निं दूतं वृणीमहे इति अभीति पर्यावर्ततेति परि आवर्तत ततः देवाः अभवन् परेति असुराः यस्य एवं विदुषः अग्निं दूतं वृणीमहे इति अन्वाहेत्यनु आह भवति आत्मना परेति अस्य भ्रातृव्यः भवति अध्वरवतीमित्यध्वरवतीम् अन्विति आह भ्रातृव्यम् एव एतया ध्वरति शोचिष्केश इति शोचिः केशः तम् ईमहे इति आह पवित्रम् एव एतत् यजमानम् एव एतया पवयति समिद्ध इति समिद्धः अग्ने आहुतेत्या आहुता इति आह परिधिमिति परिधिम् एव एतम् परीति दधाति अस्कन्दाय यत् अतः ऊर्ध्वम् अभ्यादध्यादित्यभि आदध्यात् यथा बहिः परिधीति बहिः परिधि स्कन्दति तादृक् एव तत् त्रयः वै अग्नयः हव्यवाहन इति हव्यावाहनः देवानाम् कव्यवाहन इति कव्यावाहनः पितॄणाम् सह रक्षा इति सह रक्षाः असुराणां ते एतरिः एति शगुंसन्ते एमां वरिष्यते एमाम् इति वृणीध्वं हव्यवाहनमिति हव्यावाहनम् इति आह यः एव देवानां तं वृणीते आरुषेयं वृणीते बन्धो एव न
एति अथो इति सन्तत्या इति संतत्यै परस्तात् अर्वाचः वृणीते तस्मात् परस्तात् अर्वाञ्चः मनुष्यान् पितरः अनुप्रेति पिपते अग्ने महान् असि इति आह महान् हि एषः यत् अग्निः ब्राह्मण इति आह ब्राह्मणः हि एषः भारत इति आह एषः हि देवेभ्यः हव्यं भरति देवेद्ध इति देवा इद्धः इति आह देवाः हि एतम् ऐन्धत मन्विद्ध इति मनु इद्धः इति आह मनुः हि एतम् उत्तर इत्युत्तरः देवेभ्यः ऐन्धात् ऋषिष्टुत इत्यऋषि स्तुतः इति आह ऋषयः हि एतम् अस्तुवन् विप्रानुमदित इति विप्र अनुमदितः इति आह विप्र आह हि एते यत् शुश्रुवागुंसः कविशस्त इति कविशस्तः इति आह कवयः हि एते यत् शुश्रुवागुंसः ब्रह्मसगुंशित इति ब्रह्म सगुंशितः इति आह ब्रह्मसगुंशित इति ब्रह्म सगुंशितः हि एषः घृताहवन इति घृता आहवनः इति आह घृताहुतिरिति घृता आहुतिः हि अस्या प्रियतमेति प्रियातमा प्रणीरिति प्राणीः यज्ञानाम् इति आह प्रणीरिति प्राणीः हि एषः यज्ञानाम् रथीः अध्वराणाम् इति आह एषः हि देवरथ इति देवरथः अतूर्तः होता इति आह न हि एतं कः च न तरति तूर्णिः हव्यवाडिति हव्यावाट् इति आह सर्वं हि एषः तरति आस्पात्रं जुहुः देवानाम् इति आह जुहुः हि एषः देवानाम् चमसः देवपान इति देवापानः इति आह चमसः हि एषः देवपान इति देवापानः अरान् इव अग्ने नेमिः देवान् त्वं परिभूरिति परिभूः असि इति आह देवान् हि एषः परिभूरिति परिभूः यत् ब्रूयात् एति वः देवान् देवयत इति देवायते यजमानाय इति भ्रातृव्यम् अस्मै जनयेत् एति वः देवान् यजमानाय इति आह यजमानम् एव एतेन वर्धयति अग्निम् अग्ने एति वः सोमम् एति वः इति आह देवता आह एव तत् यथा पूर्वमिति यथा पूर्वम् उपेति ह्वयते एति च अग्ने देवान् वः सुयजेति सुयजा च यजा जातवेद इति जातवेदः इति आह अग्निम् एव तत् समिति शति सः अस्य सगंशित इति संशितः देवेभ्यः हव्यं वहति अग्निः होता इति आह अग्निः वै देवानाम् होता यः एव देवानाम् होता तं वृणीते स्मः वयम् इति आह आत्मानम् एव सत्त्वमिति सत् त्वं गमयति साधु ते यजमान देवता इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते यत् ब्रूयात् यः अग्निम् होतारम् अवृथाः इति अग्निना उभयतः यजमानम् परीति गृह्णीयात् प्रमायुक इति प्रामायुकः स्यात् यजमानदेवत्येति यजमान देवत्या वै जुहुः भ्रातृव्यदेवत्येति भ्रातृव्या देवत्या उपभृदित्युपभृत् यत् द्वे इति इव ब्रूयात् भ्रातृव्यम् अस्मै जनयेत् घृतवतीमिति घृतवतीम् अध्वर्यो इति सृचम् एति अस्य स्व इति आह यजमानम् एव एतेन वर्धयति देवायुवमिति देवायुवम् इति आह देवान् हि एषा अवति विश्ववारामिति विश्ववाराम् इति आह विश्वम् हि एषा अवति ईडामहै देवान् ईडेन्यान् नमस्याम नमस्यान् यजाम यज्ञियान् इति आह मनुष्या आह वै ईडेन्या आह पितरः नमस्या आह देवाः यज्ञिया आह देवता आह एव तत् यथा भागमिति यथा भागं यजति त्रीन् तृचान् अन्विति ब्रूयात् राजन्यस्य त्रयः वै अन्ये राजन्यात् पुरुषाः ब्राह्मणः वैश्यः
शूद्रः तान् एव अस्मै अनुकानित्यनूकान् करोति पञ्चदशेति पञ्चादश अन्विति ब्रूयात् राजन्यस्य पञ्चदश इति पञ्चादशः वै राजन्यः स्वे एव एनं स्तोमे प्रतीति स्थापयति त्रिष्टुभा परीति दधाति इन्द्रियं वै त्रिष्टुक इन्द्रियकाम इति इन्द्रियकामः खलु वै राजन्यः यजते त्रिष्टुभा एव अस्मै इन्द्रियं परीति गृह्णाति यदि कामयेत ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अस्तु इति गायत्र्या परीति दध्यात् ब्रह्मवर्चसमिति ब्रह्मवर्चसं वै गायत्री ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव भवति सप्तदशेति सप्तदश अन्विति ब्रूयात् वैश्यस्य सप्तदश इति सप्तदशः वै वैश्यः स्वे एव एनं स्तोमे प्रतीति स्थापयति जगत्या परीति दध्यात् जागताः वै पशवः पशुकाम इति पशुकामः खलु वै वैश्यः यजते जगत्या एव अस्मै पशून् परीति गृह्णाति एकविंशतिमित्येकविंशतिम् अन्विति ब्रूयात् प्रतिष्ठा कामस्येति प्रतिष्ठा कामस्य एकविंश इत्येकविंशः स्तोमानां प्रतिष्ठेति प्रतिष्ठा प्रतिष्ठित्या इति प्रतिष्ठित्यै चतुर्विंशतिमिति चतुर्विंशतिम् अन्विति ब्रूयात् ब्रह्मवर्चसकामस्येति ब्रह्मवर्चसा कामस्य चतुर्विंशत्यक्षरेति चतुर्विंशति अक्षर गायत् चतुर्विंशत्यक्षरेति चतुर्विंशति अक्षर गायत्री गायत्री ब्रह्मवर्चसमिति ब्रह्मवर्चसम् गायत्र्या एव अस्मै ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे त्रिगुंशतम् अन्विति ब्रूयात् अन्नकामस्येत्यन्नकामस्य त्रिगुंशदक्षरेति त्रिगुंशत् अक्षर विराडिति विराट् अन्नम् विराडिति विराट् विराजेति विराजा एव अस्मै अन्नाद्यमित्यन्न अद्यम् अवेति रुन्धे द्वात्रिगुंशतम् अन्विति ब्रूयात् प्रतिष्ठा कामस्येति प्रतिष्ठा कामस्य द्वात्रिगुंशदक्षरेति द्वात्रिगुंशत् अक्षर अनुष्टुगित्यनुस्तुक् अनुष्टुबित्यनुस्तुप् छन्दसा प्रतिष्ठेति प्रतिष्ठा प्रतिष्ठित्या इति प्रतिष्ठित्यै षट्त्रिगुंशतमिति षट्त्रिगुंशतम् अन्विति ब्रूयात् पशुकामस्येति पशुकामस्य षट्त्रिगुंशदक्षरेति षट्त्रिगुंशत् अक्षर बृहति बार्हताः पशवः बृहत्या एव अस्मै पशून् अवेति रुन्धे चतुश्चत्वारिगुंशतमिति चतुश्चत्वारिगुंशतम् अन्विति ब्रूयात् इन्द्रियकामस्येति इन्द्रियकामस्य चतुश्चत्वारिगुंशदक्षरेति चतुश्चत्वारिगुंशत् अक्षर त्रिष्टुक इन्द्रियं त्रिष्टुप त्रिष्टुप त्रिष्टुभा एव अस्मै इन्द्रियम् अवेति रुन्धे अष्टाचत्वारिगुंशतमित्यष्टाचत्वारिगुंशतम् अन्विति ब्रूयात् पशुकामस्येति पशुकामस्य अष्टाचत्वारिगुंशदक्षरेत्यष्टाचत्वारिगुंशत् अक्षर जगति जागताः पशवः जगत्या एव अस्मै पशून् अवेति रुन्धे सर्वाणि छन्दागम् ఓం నమో భగవత్యై సహస్రదళ పద్మస్థాయై నమో నమః. అదిగో మాతృమూర్తి అద్భుతమైనటువంటి అనేక బీజాక్షరయుతమైనటువంటి మంత్ర విశేషాలతో లెక్కలేనన్ని దళాలతో కూడినటువంటి పద్మం మధ్యలో ఆవిర్భవించి విశాలమైనటువంటి తామరరేకుల వంటి కన్నులతో తనను ఉపాసించినటువంటి స్వామి సప్తగిరి సార్వభౌముడి హృదయానికి ఆనందాన్ని కలిగిస్తూ స్వయంగా అద్భుతమైనటువంటి వధువుగా స్వామివారి హృదయంలో స్థానాన్ని పొందింది. ఆశ్చర్యంగా ఉంటుంది. దేవతా నికరం దేవస్వరూపం ఆ విశేషమైనటువంటి విధానాన్ని తెలియజేస్తుంది. భగవంతుడు తన యొక్క హృదయంలో ఉన్నటువంటి శక్తిని ఆవిర్భవింపజేశాడు. ఎవడి యొక్క శక్తి వాడికంటే భిన్నం కాదు.
జీవుడిలో కూడా అంతే. తక్కువలో ఉన్న ఒక చీమలో ఉన్న శక్తి తక్కువైనా, లేదా ఒక పెద్ద ఏనుగులో ఉన్న శక్తి ఎక్కువైనా, అన్నిటినీ కాపాడేటువంటి, అన్నిటినీ తిప్పేటువంటి శక్తి ఆ స్వరూపంతో చాలా గొప్పది, పెద్దదైన మౌలికమైన రూపం మాత్రం ఒకటే. శక్తి నిరాకారం. నిరాకారమైనటువంటి ఆ శక్తి సాకారమైనటువంటి రూపంతో కూడినటువంటి విశ్వానికి కారణమవుతోంది. అందుకనే ఇక్కడ విశాలమైనటువంటి కన్నులతో సగుణ సాకార రూపంతో స్వామివారి యొక్క తపఫలితంగా ఆవిర్భవించినటువంటి దివ్యమూర్తి, దేవతామూర్తిగా చక్కగా పద్మావతి దివ్యమూర్తిగా ఆవిర్భవించి శాస్త్రమర్యాదానుసారం ఇక్కడ అదిగో పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి సాంకేతికమైన రూపంతో స్వామివారి పాదాల దగ్గర చక్కగా ఘంటానాదాల మధ్య ఆ చిరునవ్వులతో కూడినటువంటి సగుణ రూపంలో ప్రకాశిస్తున్నటువంటి స్వామికి తగిన ఈడు జోడుగా అమ్మవారు స్వర్ణ సింహాసనం మీద తిరుచుకనూరు మహాసామ్రాజ్ఞిగా, ఒకప్పుడు భృగు మహర్షి సంకల్పతనయ భార్గవిగా కనబడినటువంటి మూర్తి పద్మావతి దివ్యమూర్తిగా, యువతిగా ఇక్కడ కనబడుతూ స్వామివారి శక్తిగా సర్వజ్ఞురాలుగా ప్రకాశిస్తుంది. అందుకనే సర్వజ్ఞే సర్వవరదే సర్వమంగళదాయిని సర్వసమ్మానితే దేవి పద్మావతి నమోస్తుతే అని అమ్మవారిని కీర్తిస్తారు. అమ్మా పరమాత్మతో అభిన్నమైనటువంటిది. ఎలాగైతే ఒక వ్యక్తి యొక్క శక్తి ఆ వ్యక్తితో బాటే ఉంటుంది, వ్యక్తి ఎక్కడికి పోతే శక్తి అక్కడ, ఆ విధంగా ఇక్కడ పరమాత్మ యొక్క శక్తి ఇక్కడ అదిగో ఆనంద కర్పూర నీరాజన పూర్వకంగా మాంగళ్య ధారణ స్వీకరిస్తున్నారు. పద్మావతి రమణ గోవింద గో. పశుభిరితి పశుభిః సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జానదభిజానత్ సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం శ్రేయో వసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతపగ్స్తపన్నభితపన్ రోచనో రోచమానః శోభనః శోభమానః కళ్యాణః.
यः एवं वेद यत् एकया आघारयेदित्य आघारयेत् एकां प्रीणीयात् यत् द्वाभ्यां द्वे इति प्रीणीयात् यत् तिसृभिरिति तिसृभिः अतीति तत् रेचयेत् मनसा एति घारयति मनसा हि अनाप्तम् आप्यते एतिर्यञ्चम् एति घारयति अचम्बट्कारमित्यचम्बट्कारं वाक् चापनः च आर्तीयेताम् अहं देवेभ्यः हव्यं वहामि इति वाक् अब्रवीत् अहं देवेभ्यः इति मनः तौ प्रजापतिमिति प्रजापतिं प्रश्नम् ऐतां सः अब्रवीत् प्रजापतिरिति प्रजापतिः दूतीः एव त्वं मनसः असि यत् हि मनसा ध्यायति तत् वाचा वदति इति तत् खलु तुभ्यं न वाचा जुहवन् इति अब्रवीत् तस्मात् मनसा प्रजापतय इति प्रजापतये जुह्वति मनः इवाहि प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्यै परिधीनिति परिधीन् समिति पार्ष्टि पुनाति एव एनान् त्रिः मध्यमम् त्रयः वै प्राणा इति प्राणाः प्राणानिति प्राणान् एव अभीति जयति त्रिः दक्षिणार्ध्यमिति दक्षिणार्ध्यं त्रयः इमे लोकाः इमान् एव लोकान् अभीति जयति त्रिः उत्तरार्ध्यमित्युत्तरार्ध्यं त्रयः वै देवयाना इति देवयानाः पन्थानः तान् एव अभीति जयति त्रिः उपेति वाजयति त्रयः वै देवलोका इति देवलोकाः देवलोकानिति देवलोकान् एव अभीति जयति द्वादश समिति पद्यन्ते द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सरम् एव प्रीणाति अथो इति संवत्सरमिति संवत्सरम् एव अस्मै उपेति दधाति सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्य इति समष्ट्यै आघारमित्या आघारम् एति घारयति तिरः इव वै सुवर्ग इति सुवहागः लोकः सुवर्गमिति सुवहागम् एव अस्मै लोकं प्रेति रोचयति रुजुम् एति घारयति रुजुः इव हि प्राण इति प्राणः सन्ततमिति संततम् एति घारयति प्राणानामिति प्राणानाम् अन्नाद्यस्येत्यन्ना अद्यस्य सन्तत्या इति सन्तत्यै अथो इति रक्षसाम् अपहत्या इत्यपहत्यै यं कामयेत प्रमायुक इति प्रामायुकः स्यात् इति जिह्मं तस्य एति घारयेत् प्राणमिति प्राणम् एव अस्मात् जिह्मं नयति ताजक प्रेति नीयते शिरः वै एतत् यज्ञस्य यत् आघार इत्या आघारः आत्मा ध्रुवा ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवेशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ
చేది విటీలు పూని బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా